भगवते वासुदेवाय। सप्तमस्कन्धः अथ षष्ठोऽध्यायः। प्रहराद उवाच, कौमार आचरेत् प्राज्ञो धर्मान् भागवतानिह। दुर्लभं मानुषं जन्म तदप्यध्रुवमर्थदं, यथा हि पुरुषस्येह विष्णोः पादोपसर्पणं। यदेश सर्वभूतानां प्रिय आत्मेश्वरः सुहृत्। सुखमैन्द्रियकं दैत्या देहयोगेन देहिनां, सर्वत्र लभ्यते दैवाद् यथा दुःखमयत्नतः। तत्प्रयासो न कर्तव्यो यत आयुर्व्ययः परं, न तथा विन्दते क्षेमं मुकुन्दचरणाम्बुजम्। ततो यतेत कुशलः क्षेमाय भयमाश्रितः, शरीरं पौरुषं यावन् न विपद्येत पुष्कलं। पुंसो वर्षशतं ह्यायुस्तदर्धं चाजितात्मनः। निष्फलं यद सौरात्र्यां शेतेन्धं प्रापितस्तमः। मुग्धस्य बाल्ये कौमारे क्रीडतो याति विंशतिः, जरया ग्रस्तदेहस्य यात्यकल्पस्य विंशतिः। दुरापूरेण कामेन मोहेन च बलीयसा, शेषं गृहेषु सक्तस्य प्रमत्तस्यापयातिः। को गृहेषु पुमांसक्त मात्मानमजितेन्द्रियः, स्नेहपाशैर्दृढैर्बद्ध मुत्सहेत विमोचितुम्। कोऽन्वर्थतृष्णां विसृजेत् प्राणेभ्योऽपि य ईप्सितः। यं क्रीडात्यशुभिः प्रेष्ठैस्तस्करः सेवको वणिक्। कथं प्रियाया अनुकम्पितायाः संगं रहस्यं रुचिरांश्च मन्त्रान्। सुहृत्सु च स्नेहसितः शिशूनां, कलाक्षराणामनुरक्तचित्तः। पुत्रान् स्मरंस्ता दुहित्रीर्हृदया, भ्रातॄन् स्वश्रीर्वा पितरौ च दीनौ। गृहान् मनोज्ञोरुपरिच्छदांश्च, वृत्तिश्च कुल्याः पशुभृत्यवर्गान्। त्यजेत कोशस्कृदिवेहमानः, कर्माणि लोभादवितृप्तकामः। औपस्थ्यजैव्यं बहुमन्यमानः, कथं विराज्येत दुरन्तमोहः। कुटुम्बपोषाय वियन्निजायुर् न बोध्यतीर्थं विहतं प्रमत्तः। सर्वत्र तापत्रयदुःखितात्मा, निर्भिद्यते न स्वकुटुम्बरामः। वित्तेषु नित्याभिनिविष्टचेता, विद्वांश्च दोषं परवित्तहर्तुः।
प्रेतेह चाथाप्यजितेन्द्रियस्त दशान्तकामो हरते कुटुम्बी विद्वानपीत्थं दनुजाः कुटुम्बं पुष्णन् स्वलोकायन कल्पते वै यः स्वीयपारक्य विभिन्न भावस्तमः प्रपद्येत यथा विमूढः यतो न कश्चित् क्वच कुत्रचिद्वा दीनः स्वमात्मानमलं समर्थः विमोचितुं कामदृशां विहार क्रीडामृगो यन्निगडो विसर्गः ततो विदुरात् परिहृत्य दैत्या दैत्येषु सङ्गं विषयात्मकेषु उपेत नारायणमादिदेवं समुक्तसङ्गैरीशितोपवर्गः न ह्यच्युतं प्रीणयतो बहवायासो सुरात्मजाः आत्मत्वात् सर्वभूतानां सिद्धत्वादिह सर्वतः परावरेषु भूतेषु ब्रह्मान्तस्थावरादिषु भौतिकेषु विकारेषु भूतेष्वथ महत्सु च गुणेषु गुणसाम्ये च गुणव्यतिकरे तथा एक एव परो ह्यात्मा भगवानीश्वरो व्ययः प्रत्यगात्मस्वरूपेण दृश्यरूपेण च स्वयं व्याप्यव्यापकनिर्देश्यो ह्यनिर्देश्यो विकल्पितः केवलानुभवानन्दस्वरूपः परमेश्वरः मायायान्तर्हितैश्वर्य ईयते गुणसर्गया तस्मात् सर्वेषु भूतेषु दयां कुरुत सौहृदम् आसुरं भावमुन्मुच्य यया तुष्यत्यधोक्षजः तुष्टे च तत्र किमलाभ्यमनन्त आद्ये किं तैर्गुणव्यतिकरादिहये स्वसिद्धाः धर्मादयः किम गुणेन च काङ्क्षितेन सारञ्जुषां चरणयोरुपगायतां नः धर्मार्थकाम इति योभिहितस्त्रिवर्ग इच्छात्रयेन यदमौ विविधा च वार्ता मन्ये तदेतदखिलं निगमस्य सत्यं स्वात्मार्पणं स्वसुहृदः परमास्य पुंसः ज्ञानं तदेतदमलं दुरवापमाह नारायणो नरसखः किल नारदाय
एकांतिनां भगवतस्तदकिंचनानां पादारविन्दरजसाप्लुतदेहिनां स्यात्। श्रुतमेतन्मया पूर्वं ज्ञानं विज्ञानसंयुतं धर्मं भागवतं शुद्धं नारदाद्देवदर्शनात्। दैत्यपुत्रा ऊचुः प्रहरादत्वं वयं चापि नर्तेन्यं विदमहे गुरुं। एताभ्यां गुरुपुत्राभ्यां बालानामपि हीश्वरौ। बालस्यान्तः पुरस्थस्य महत्सङ्गो दुरन्वयः छिन्धिनः संशयं सौम्य स्याच्चेद्विश्रम्भकारणम्। ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रहरादानुचरिते षष्ठोऽध्यायः। श्रीकृष्णार्पणमस्तु।